ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र त्रयोदशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयोदशे पाठे तत्र सर्वादौ वयं तावत् हृक्रोर्न्यतरस्यामिति सूत्रे पठितवन्तः यत् हृक्रोः गत्यर्थादिषु अनन्तरभावात् अप्राप्ते एषा विभाषा भवति। हृक्रोः अर्थान्तरे तु प्राप्तविभाषैव भवति। तत्र अभ्यवहारयति सैन्धवान् सैन्धवैर्वा इति उभयथा विभवति। विकारयति सैन्धवान् सैन्धवैर्वा इति कृ धातोः अपि उभयथा तत्र अण्यन्तावस्थायां विद्यमानस्य कर्मत्वं विकल्पेन अण्यन्तावस्थायां भवति इति पठितम्। ततः अभिवादिदृशोरात्मनेपदे वाच्यम् इति वार्तिकं तत्र अस्माभिः पठितम्। तत्र अभि उपसर्गपूर्वकः यः वदधातुः एवं खलु तस्य अपि च दृशधातुः यः वर्तते ण्यन्तः तस्य च विकल्पेन ण्यन्तावस्थायां विद्यमानः यः प्रयोज्यकर्ता सः कर्मत्वं प्राप्नोति। अतः अभिवादयते दर्शयते देवं भक्तः भक्तेन वा इति तत्र उदाहरणं दृष्टम्। तदनन्तरम् अधिशींस्थासां कर्म इति सूत्रम् अस्माभिः पठितम्। तत्र सूत्रार्थः दृष्टः। अधिपूर्वाणाम् येषाम् आधारः कर्म स्यात्, कर्मसंज्ञकः भवति इति उक्तम्। अधिशेते अधितिष्ठति अध्यास्ते वा वैकुण्ठं हरिः इति तत्र उदाहरणानि क्रमशः दृष्टानि। ततः अभिनिवेशश्च इति सूत्रम् अग्रे पठितम्। सूत्रस्य अर्थः दृष्टः। अभिनि इत्येतत् सङ्घातपूर्वस्य विशतेः आधारः कर्म स्यात्, नाम कर्मसंज्ञकः भवति इति। अभिनिविशते सन्मार्गम् इति तत्र पठितम्। उदाहरणं दृष्टम्। ततः तत्र उक्तं परिक्रयणे सम्प्रदानमन्यतरस्यामिति सूत्रादिह मण्डूकप्लुत्या अन्यतरस्यां ग्रहणमनुवर्त्य व्यवस्थितविभाषाश्रयणात् क्वचिन्न इति। अतः पापे अभिनिवेशः तत्र येषु अर्थेषु अभिनिविष्टानाम् इति भाष्ये समर्थसूत्रे भाष्ये प्रयुक्तः प्रयोगः प्रमाणं भवति इत्यपि तत्र अस्माभिः दृष्टम्। ततः सूत्रम् अग्रिमं पठितम्। उपां वध्यां वसः इति। तत्र उपादिपूर्वस्य वसतेः आधारः कर्म स्यात् इति अर्थो दृष्टः। उपवसति अनुवसति अधिवसति आवसति वा वैकुण्ठं हरिः इति सूत्रस्य अस्य उदाहरणानि दृष्टानि। पुनश्च वसेरस्यर्थस्य प्रतिषेधः इति वार्तिकम् अत्र शब्दान्तरैः
ग्रन्थकारेण उक्तम् अभुक्त्यर्थस्य न इति। अतः तत्र आधार एव भवति। अभुक्त्यर्थः यदि वसधातुः प्रयुज्यते तत्र वने इत्येव उच्यते। तस्य आधारभूतस्य वनस्य कर्मत्वं न भवति। वनम् उपवसति इति न भवति, वने उपवसति इत्येव भवति इति भावः इति तत्र अस्माभिः पठितम्। ततः अग्रे तत्र श्लोकवार्तिकं पठ्यमानम् अस्ति। कश्चन भागः तस्य पठितः, कानिचन उदाहरणानि अपि तस्य दृष्टानि। तत्र उभसर्वतसोः कार्याधिकुपर्यादिषु त्रिषु द्वितीयां म्रेडितान्तेषु ततोऽन्यत्रापि दृश्यते इति श्लोकवार्तिकमिदम् अस्माभिः पठितम्। तत्र उभयतः कृष्णं गोपाः इति एकम् उदाहरणं दृष्टं। सर्वतः कृष्णं नाम उभशब्दात् यदा तस् प्रत्ययः भवति, सर्वशब्दात् तस् प्रत्ययः यदा भवति, एवं खलु। उभशब्द सर्वशब्दप्रकृतिकः तसन्तः, तसन्तयोः प्रयोगे द्वितीया कार्या इति तत्र उक्तं खलु। अपि च उभयतः कृष्णं गोपाः इत्यत्र तद् उभयोन्यत्र अयच प्रत्ययः भवति। तस्मात् तत्र तसि प्रत्ययः, अयजन्तात् तसि प्रत्ययः उभयतः इति, एवं खलु। उभयोन्यत्र इत्ययच नाम एतेन अयच भवति इति व्याख्यायामपि उक्तम्। सर्वतः कृष्णं धिक्कृष्णाभक्तम् इति इमानि उदाहरणानि दृष्टानि। धिकः योगे, अर्थात् धिक् इति अव्ययस्य योगे केचन विचाराः इतोपि कर्तव्याः वर्तन्ते, ये तत्र व्याख्यायां सन्त्युक्ताः। एवं तर्हि गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं लक्षिताः। उभयतः कृष्णं गोपा इति कृष्णस्य पार्श्वद्वयेऽपि इत्यर्थः। आद्यादित्वात् तसिः उभयोन्यत्र इत्ययच्। षष्ठ्यर्थे द्वितीया सर्वतः कृष्णमिति कृष्णस्य सर्वेषु पार्श्वेषु गोपा इत्यर्थः। धिक्कृष्णाभक्तमिति दिक्निन्दायां कृष्णाभक्तस्य निन्द्येत्यर्थः। केचित्तु कृष्णाभक्तो निन्द्यः इत्यर्थः। प्रथमार्थे द्वितीया इत्याहुः इति केचन कथयन्ति इति भावः। सम्यक् इति एतावान् भागः, एतावत्पर्यन्तः भागः व्याख्यायाः गते पाठे पठितः। अधुना तावत् अस्य पाठस्य, अस्य प्रकरणस्य, अस्य कारकप्रकरणस्य अस्माकं क्रमे अग्रिमः पाठः आरब्धो भवति। गतपाठः 13 पाठः आसीत्, अधुना तावत् 14 पाठः कारकप्रकरणस्य अस्माकं क्रमे आरब्धो भवति। तत्र व्याख्याकारमेव अनुसरन्तः अग्रे गच्छामः। कथयति धिङ्मूर्ख इत्यत्र तु निषिद्धाचरणम् इत्यध्याहार्यं प्रयोगः अस्ति। धिङ्मूर्ख सम्बोधने प्रयुज्यते। मूर्ख तर्हि कथं सम्बोधनप्रथमा तत्र श्रूयते, कथं तत्र धिङ्मूर्खम् इति नोच्यते इति चेत् सम्बोधने मूर्खम् इति न भवति, मूर्ख इत्येव भवति। ऐङ्घ्रस्वात् सम्बुद्धेः इति किल पूर्वं पठितं। तर्हि कथं धिङ्मूर्ख इति वा न वा इति चेत् तत्र उपायान्तरं कथितं वर्तते। नाम तत्तावदेव नास्ति, तत्र अध्याहृत्य द्वितीयान्तं किमपि आनेयं। कथयति इत्यत्र तु निषिद्धाचरणम् इत्यध्याहार्यं। नाम धिङ्मूर्ख निषिद्धाचरणं, हे मूर्ख निषिद्धाचरणं धिक् इति। यदि मूर्खस्य कृते एव धिक्कारः उच्यमानः वर्तते तदा तु धिङ्मूर्खम् इत्येव वक्तव्यम् इति भावः। नाम
साधुत्वस्य सम्पादनाय कश्चन प्रकारः अत्र उक्तः इति भावः। समीचीनम्। इदानीम् अग्रे उपर्यादिषु त्रिषु एवमुक्तं खलु, द्वितीयां रेडितान्तेषु वा न वा? तद्विषये पश्यामः। तत्र उपर्यादिष्विति मूले तत्र गतपाठे पठितं खलु व्याख्यानम्। अनेन उपर्यध्यधसः सामीप्येति सूत्रोपात्तानि अव्ययानि गृह्यन्ते इति। तत्र उपरि अधः इति इमानि अव्ययानि तत्र इत्यादीनि अव्ययानि तत्र यानि पठितानि वर्तन्ते तानि अत्र गृह्यन्ते उदाहरणत्वेन। उपर्युपरि मूले उक्तं खलु, उपर्युपरि लोकं हरिः। कथयति व्याख्याता कथयति उपर्यध्यधसः सामीप्ये, उपरि अधः अधः सामीप्ये, अधसः सामीप्ये, उपर्यध्यधसः सामीप्ये इति दुर्वचनं। नाम एतेन उपरि इत्यस्य द्वित्वं भवति। अग्रे द्वित्वप्रकरणे इदम् अस्माभिः तत्र पठिष्यते। एवं खलु एतेन दुर्वचनं भवति। कथयति लोकस्य समीपे उपरि हरिरस्ति इत्यर्थः। कोऽर्थः? उपरि उपरि लोकं हरिः, न लोकस्य उपरि हरिः वर्तते इति भावः। एवं खलु उपर्यादिषु त्रिषु आम्रेडितान्तेषु द्वितीया इत्युच्यते। आम्रेडितान्तत्वं कदा लभ्यते? यदा तस्य द्वित्वं भवति। द्वित्वं च एतेन किम् उपर्यध्यधसः सामीप्ये इत्यनेन इति भावः। द्वित्वानन्तरमेव आम्रेडितपरकत्वं किल लभ्यते, अतः इदमुच्यते। एवं खलु। इदानीम् अग्रे अध्यधीति मूले उक्तं खलु, अध्यधिलोकम् इति उच्यमानमस्ति खलु। कथयति लोकस्य समीपदेशे हरिरस्ति इत्यर्थः। तत्र नाम अत्रापि हरि इत्यस्य अध्याहृत्य अर्थकथनं, हरि इति अध्याहृत्य अर्थकथनं कुर्वन्नस्ति व्याख्याता। लोकस्य समीपदेशे हरिः अस्ति इति अर्थः तेन उच्यमानः वर्तते। सम्यक्। लोकस्य समीपदेशे हरिरस्ति, हरिः अस्ति इति अर्थः उच्यते। एवं खलु। अग्रे कथयति अधोध इति उपर्यध्यधसः सामीप्ये अत्र इति त्रयः वर्तन्ते खलु, उपरि अधि अध अधस्, एतानि त्रीणि अव्ययानि वर्तन्ते खलु। अतः तानि एव अत्र उदाहरणत्वेन स्वीक्रियन्ते प्रयोगं पुरस्कृत्य। अधोध इति अधोधलोकं कथयति लोकस्य समीपे लोकस्य समीपे अधः हरिः अस्ति इत्यर्थः। सर्वत्र हरेः अर्थात् ईश्वरस्य सत्तायाः कथनमपि एतैः उदाहरणैः कृतं वर्तते ग्रन्थकारेण। किञ्च अपेक्षितमपि अत्र साधितं वर्तते। एवं खलु। तर्हि सर्वत्र पश्यन्तु, द्वितीया अस्ति लोकम् इति द्वितीया वर्तते। तर्हि सा द्वितीया कथं साधनीया इति चेत् ततोः कार्याधिकुपर्यादिषु त्रिषु द्वितीयां रेडितान्तेषु ततोऽन्यत्रापि दृश्य इति। नाम तदेव द्वितीयाविधानं, नाम एषा उपपदद्वितीया तत्र श्लोकवार्तिकेन एतेन साध्यते इति भावः। एवं खलु। अग्रे उच्यते अभितः परित इति, नाम वार्तिकम् अस्ति। अन्यत्रापि दृश्यते इति खलु उच्यते। तस्य अन्यत्रापि दृश्यते इत्यस्य एव सङ्कलनमिदं कृतं वर्तते। इतोपि अन्यत्र द्रष्टुं शक्यते द्वितीया, परन्तु तस्यैव सङ्कलनं परम् इदं वार्तिकम्। वार्तिकमादौ पठामः। अभितः परितः समया निकषाः प्रतियोगे अपि। वस्तुतः अभितः परितः समया निकषाः प्रतियोगे इति एकमेव पदं।
तत्र स्पष्टतार्थं मध्ये मूले असंहिता दृश्यते। वस्तुतः संहिता युक्तम् अर्थात् समस्तपदम् इदमेकमेव। अभितः परितः समया निकषाः प्रतियोगे नाम अभितः परितः समया निकषाः प्रति इति एतेषां षण्णां योगे अपि द्वितीया विभक्तिः भवति इति भावः। तत्र कथयति व्याख्याता ततोऽन्यत्रापि दृश्यते इत्यस्य प्रपञ्चोऽयम् इति। एवं खलु अस्य एव प्रपञ्चभूतम् इदं भवति इति भावः। योगे अपि इत्यनन्तरं द्वितीया इति शेषः इति हा प्रति योगे अपि द्वितीया विभक्तिः भवति इति भावः। तर्हि अन्यत्र नाम क्व इति चेत् अन्यत्र इत्यनेन एतानि स्थलानि अत्र लक्ष्यन्ते इति भावः। एवं खलु। ततः उदाहरणानि अभितः कृष्णम् इति मूले उदाहरणानि दत्तानि। अभितः कृष्णं परितः कृष्णं ग्रामं समया निकषा लङ्कां हा कृष्णा भक्तं सर्वस्यापि उदाहरणस्य विषये कथयिष्यति। गच्छामः क्रमशः व्याख्यातारमेव पठन्तः। किमुक्तम् अभितः कृष्णं गोपाः इति विशेषः। गोपाः सन्ति इति वा तत्र शेषत्वेन अस्माभिः अध्याहृत्य वाक्यस्य अवगमनाय प्रयोक्तुं शक्यते। एवं खलु। ततः अग्रे उच्यते कृष्णस्य पार्श्वद्वयेऽपि इत्यर्थः। अभितः नाम पार्श्वद्वयस्य कृते प्रयुज्यमानम् अव्ययम्। परितः कृष्णं कथयति कृष्णस्य सर्वेषु पार्श्वेषु गोपाः सन्ति। गोपाः इत्यर्थः नाम गोपाः सन्ति इत्यर्थः। पर्यपिभ्यां च इति तसिल् अग्रे तद्धितेषु पठिष्यते इदं सूत्रम्। तसिल् इति प्रत्ययविधायकं सूत्रम् अग्रे तद्धितेषु पठिष्यते। सम्यक्। अग्रे ग्रामं समया निकषेति इत्यस्ति खलु। तर्हि तत्र कथयति समया निकषा इति आकारान्ते अव्यये इति। वा न वा स्त्रीलिङ्गत्वं तु अत्र न शङ्कनीयम्। अव्ययभूतमेव इदम् उभयमपि। अग्रे उच्यते ग्रामम् इत्यस्य प्रत्येकम् इत्यन्वयः। प्रत्येकम् अन्वयः नाम ग्रामं तत्र उदाहरणं दत्तं खलु। ग्रामं समया परन्तु किमुच्यते समया निकषा इति आकारान्ते ग्रामं समया निकषयति तथा नास्ति खलु। मूले तु निकषा इति पृथक्तया उक्तं खलु। निकषा लङ्काम्। अतः व्याख्यातुः पुरतः तादृशः पाठः अस्ति इति चिन्तयामि यत्र ग्रामं समया निकषा इति एकमेव उदाहरणं प्रदत्तं वर्तते। परन्तु अस्मत्पुरतः यत् पुस्तकं वर्तते तत्र तु ग्रामं समया इति एकम् उदाहरणं निकषा लङ्काम् इति च उदाहरणान्तरं दृश्यते। एवं खलु। ततः अग्रे कथयति समया निकषा इति आकारान्ते अव्यये ग्रामम् इत्यस्य प्रत्येकमन्वयः। अस्तु ग्रामस्य समीपे इत्यर्थः। आम् यदि तथापि वाक्यं कुर्मः तर्हि ग्रामस्य समीपे इति अर्थः भवति। निकषा लङ्काम् इत्यस्य तु अर्थः लङ्कायाः समीपे इति अर्थः भवति। परन्तु एतदव्ययद्वययोगे द्वितीया विभक्तिः इति तु स्मर्तव्यं। समीचीनम्। अग्रे कथयति निकषान्तिके समयान्तिकमध्ययोः इति चामरः इति। निकषान्तिके समयान्तिकमध्ययोः नाम अनयोः अर्थे नाम एषु अर्थेषु एते प्रयुज्येते इति भावः। निकषान्तिके समयान्तिके नाम निकषा अन्तिके नाम समीपे अन्तिकशब्दस्य समीपार्थः
समीपे इत्यर्थो भवति। समया अन्तिकमध्ययोः इति च अमरः नाम अमरकोशे तत्र सामीप्यार्थः उक्तः वर्तते इति भावः कथयति। विलङ्घ्य लङ्कान् निकषाः हनिष्यति इति माघः। विलङ्घ्य लङ्कान् निकषाः हनिष्यति नाम समुद्रं विलङ्घ्य लङ्कान् निकषः नाम लङ्कायाः समीपे हनिष्यति, हननं करिष्यति कः? आञ्जनेयः। अथवा माघे तत्र कस्मिंश्चित् प्रसङ्गे अयं प्रयोगः कृतः स्यात् द्रष्टव्यम् इति माघः कथयति इति। सम्यक्। ततः हा इति अस्ति खलु वार्तिके अग्रे। हा कृष्णाभक्तं, कृष्णस्य अभक्तं कृष्णाभक्तम् एवं खलु कथयति। हा इति आकारान्तम् अव्ययं खेदे नाम खेदार्थे भवति। हा विषाद शुगर्तिषु शुक् अर्थात् शोकः एवं खलु। शुगर्तिषु नाम अर्तिः नाम दुःखी इति येषु अर्थेषु इदम् अव्ययं प्रयुज्यते। तदा तस्य शोच्यते इत्यर्थः कथयति मूले। तस्य शोच्यते इत्यर्थः नाम कृष्णाभक्तः शोच्यः इत्यर्थः इत्यन्ये। शोच्यः नाम खेदः अस्ति। भोः कृष्णस्य भक्तिं न करोति चेत् तव जीवनं व्यर्थम् इति ग्रन्थकारस्य उदाहरणदाने प्रयोजनं। भाष्ये तु एतादृशानि उदाहरणानि न दृश्यन्ते, तत्र तु भिन्नत्वेन उदाहरणानि भवन्ति। परन्तु दीक्षितमहोदयः सम्प्रदायानुरोधेन एतादृशानि उदाहरणानि तत्र प्रददाति। भवतु नाम अस्माकम् उद्देश्यं तु विषयबोधः। वयं तत्र शब्दान्तरमपि स्वीकर्तुं शक्नुमः, क्लेशो नास्ति। हा रामाभक्तम् इत्यपि वक्तुं शक्नुमः। हा रावणभक्तम् इत्यपि खलु वक्तुं शक्नुमः। रावणाभक्तम् अथवा सर्वत्र अभक्तम् इत्येव कथनीयमिति नास्ति खलु। रावणस्य भक्तः चेत् दुष्ट एव सः अपि, सोऽपि शोचनीयः एव वा न वा? अस्तु। प्रतियोगमुदाहरति नाम प्रति इति यदव्ययं तद् योगे उदाहरति। बुभुक्षितमिति कथयति। बुभुक्षितं न प्रतिभाति किञ्चित् एवं खलु। बुभुक्षितं न प्रतिभाति किञ्चित् तर्हि अत्र प्रतिना योगः कृतः वर्तते वाक्ये, अतः बुभुक्षितम् इति द्वितीयः भवति इति भावः। कथयति क्षुधार्तस्य किञ्चिदपि न स्फुरति इत्यर्थः नाम बुभुक्षास्य तादौ आहारः अपेक्षितः, अन्यथा अन्यानि कार्याणि तु सुतरां तस्य न रोचन्ते, तस्मै वा न रोचन्ते। कथयति भादीप्तौ नाम भाति इत्यस्य रूपसिद्धिं कथयति। भादीप्तौ इह तु उपसर्गबलात् स्फुरणे वर्तते नाम स्फुरणार्थे अयं धातुः वर्तते। उपसर्ग नाम प्रतीति उपसर्गबलात्। ततः लक्षणादौ अवृत्तेः प्रतेर्न कर्मप्रवचनीयत्वं लक्षणेऽथं भूताख्यानभागवीप्सासु प्रतिपर्यणमः इति अग्रे पठिष्यति। प्रवचनीयकाण्डम् अचिरेण एव अत्र कर्मप्रवचनीयाः इत्यतः आरप्स्यते। नाम स्फुरणार्थे वर्तते, अतः लक्षणादिषु अर्थेषु अस्य अवृत्तिः वर्तते, नाम तेषु अर्थेषु अयम् अर्थः नास्ति इति कृत्वा प्रति इत्येतस्य कर्मप्रवचनीयत्वं नास्ति। कथयति एवञ्च कर्मप्रवचनीययुक्ते द्वितीया इत्यनेन गतार्थत्वं न भवति, नाम तेन एव अत्र गतार्थत्वम् इति न भवति इति भावः। अतः अत्र प्रति इत्यस्य इत्यस्य उभसर्वतसः इत्यादि श्लोकवार्तिके अन्यत्रापि दृश्यते इति यदुक्तं, तत्र अन्यत्र कोटौ अन्यत्र इत्यस्यां कोटौ अस्यापि अन्तर्भावः कर्तव्यः एव इति। अस्य नाम प्रति इत्येतस्य एवं खलु। इतोपि केचन शब्दाः भवितुमर्हन्ति। यथा यावत् इति वर्तते, वदामः खलु वयं तत्र इत्थं प्रायशः वाक्यानि वयं प्रयुञ्ज्महे। यथा
कन्याकुमारीतः आरभ्य कश्मीरप्रान्तं यावत् भारतदेशः अस्ति इति खलु प्रयुञ्जमहे। तर्हि तत्र कथं द्वितीया प्रान्तं यावत्, तर्हि कथं तत्र द्वितीया इति चेत् तत्र यावत् इति शब्दयोगे द्वितीया केन उच्यते? ततः अन्यत्रापि दृश्यते, अन्यत्र कोटु तत्र यावदिति शब्दः अपि अन्तर्भाव्यते इति केचन कथयन्ति विद्वांसः। प्रकारान्तरं द्वितीया साधनाय तत्र यदि किञ्चन भवति तदपि द्रष्टुं शक्यते, क्लेशो नास्ति। अस्तु इति एतावान् कश्चन विशेषः अस्माभिः अत्र पठितः। अधुना तावत् तत्र अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। तच्च सूत्रं भवति एवम्। अन्तरान्तरेण युक्ते इति। अन्तराश्च अन्तरेणश्च एवं खलु। अन्तरान्तरेणे इतरेतरयोगद्वन्द्वः, अथवा पुंलिङ्गे वक्तव्यं चेत् अन्तरान्तरेण ताभ्यां युक्तम् अन्तरान्तरेण युक्तं तृतीया समासः, इतरेतरयोगद्वन्द्वगर्भतृतीया समासः। ततश्च अन्तरान्तरेण युक्ते इत्युक्तं खलु। आम्, व्याख्याता किं कथयति पश्यामः। अन्तरा इति आकारान्तम् अव्ययं, न तु टाबन्तं, नाम एतत् टाबन्तम् अस्ति इति न भ्रमणीयम्, इति न शङ्कनीयम्। अन्तरेण इति अपि अव्ययमेव, इदमपि अव्ययमेव अस्ति, न तु तृतीयान्तम्, इदं तृतीयान्तं नास्ति। एवं खलु इति भाष्ये स्थितं। भाष्ये इत्थं तत्र उक्तं वर्तते इति भावः। कथयति आम्, अग्रे एषः तु उदाहरणानि कथयति। सूत्रस्य अर्थः यः उक्तः सः अधुना द्रष्टव्यः। आभ्यां योगे द्वितीया स्यात्, एवं खलु। अन्तरा अन्तरेण इति यद्वयम् अव्ययं वर्तते, विना इत्येतस्मिन् अर्थे यदिदम् अव्ययद्वयं प्रयुज्यते, नैव अन्तरा इति मध्यार्थे प्रयुज्यते अव्ययम्, अन्तरेण इति विना इत्येतस्मिन् अर्थे प्रयुज्यते अव्ययम्। अतः अनयोः द्वयोः योगे अपि द्वितीया विभक्तिः भवति। एषा अपि उपपदविभक्तिरेव वर्तते। उपसर्वतसोः कार्या इत्यनेन पठिता समग्राया द्वितीया, तत्रैव अपितः परितः समयानिक्षा इत्यादिना वा तत्र अपि च अन्तरान्तरेण युक्ते इत्यनेन च पठिता या द्वितीया सा एषा द्वितीया उपपदद्वितीयैव, यतोहि कारके एषा द्वितीया न विधीयमाना वर्तते। अतः सम्यक् अग्रे कथयति। तव च मम च मध्ये हरिः इत्यर्थः। आदौ उदाहरणं द्रष्टुं व्याख्यात्रा उदाहरणं प्रति इङ्गितं कृतं वर्तते। अन्तरा त्वां मां हरिरिति मूले अवलोक्यताम्। अन्तरा त्वां मां हरिः नाम तव च मम च मध्ये हरिः इत्यर्थः। अन्तरा मध्ये इत्यमरः, नाम मध्यार्थे अन्तरा इति अव्ययं भवति इत्यत्र अमरकोशकारोऽपि कथयति इति भावः। एवं किल। ततः अन्तरेण हरिं मूले अन्तरेण हरिं सुखं। हरिः यदि नास्ति तर्हि न केनापि तत्र सुखस्य चिन्तनमपि कर्तुं शक्यते इति भावः। तदेव कथयति हरेर्वर्जने सुखं नास्ति इत्यर्थः। हरिः ग्राह्यः, हरिः
शरणीकर्तव्यः, हरेः शरणं प्रति गन्तव्यं। हरिर्नाम ईश्वरः, विभुः, व्यापकः, परमात्मा। सम्यक् अग्रे कथयति, पृथक् विनानन्तरेण अर्थे, नाम पृथक् विना अन्तरेण अर्थे, हिरुक् इत्यपि अस्ति, सन्धिवशात् तत्र ङकारः श्रूयते। हिरुं नाना च वर्जने, नाम एते शब्दाः अथवा इमानि अव्ययानि वर्जनार्थे भवन्ति इति भावः। विना इत्यपि योजनीयम् अत्र, तत् पृथक् स्थले उक्तं स्यात् वा द्रष्टव्यम्। इत्यमरः इति अमरकोशे उक्तम् इति भावः। कथयति, किमनयोः अन्तरेण गतेन इत्यत्र तु अन्तरशब्दो विशेषवाची, किम् अनयोः अन्तरेण गतेन, अनयोः मध्ये अन्तरं यद् अत्र जातं तेन अन्तरेण गतेन किं, तत्र तु विशेषवाची भवति, तत्र तस्य अव्ययित्वं नास्ति। एवं खलु, अन्तर इति शब्दस्य तृतीयान्तं तद् इति भावः। कथयति, अनयोर्विशेषेण ज्ञातेन इत्यर्थः इति भावः। नाम अयं तत्र अर्थः अवगन्तव्यः वाक्यस्य। अतः अन्तरशब्दस्य तृतीयान्तः अन्तरेण इति भिन्नः विषयः, अन्तरेण इति तु एकम् अकारान्तम् अव्ययमेव भिन्नं वर्तते इति भावः। व्याख्याता कथयति, अत्र अन्तरेण इत्यस्य तृतीयान्तत्वात् अव्ययत्वाभावान् तद्योगे द्वितीया, एवं खलु, स्पष्टमेव। कथयति, न चैवं सति हरोनन्तरा संयोगः इत्यत्र द्वयोश्चैवान्तरा कश्चित् इति भाष्यप्रयोगः कथमिति शङ्क्यं। भाष्ये प्रयोगः कृतः वर्तते, द्वयोः च एव अन्तरा कश्चित् इति। तर्हि तत्र अन्तरा इति शब्दः वर्तते, कथं द्वयोः इति षष्ठी सप्तमी वा प्रयुज्यते, द्वौ इति खलु वक्तव्यम् इति न शङ्कनीयमिति कथयति, मध्यत्वनिमित्तम् अवधित्वं हि ययोर्निर्णीतं तत्र द्वितीया, खलु, मध्यत्वनिमित्तं यद् अवधित्वं भवति तद् ययोः मध्ये निर्णीतं भवति, तत्र द्वितीया भवति। ययोस्तु न तन्निर्णयः, तत्र सम्बन्धसामान्ये षष्ठ्येव भवति। कुतः? कथयति, युक्तग्रहणादिति कैयटः, खलु, षष्ठी एव भवति। युक्तग्रहणसामर्थ्यात् इति कथयति, इति कैयटः कथयति। नाम युक्तग्रहणं कुतः? अन्तरान्तरेण तावदेव वदति चेदपि अर्थः बुध्यते खलु। युक्ते इति कुतः वक्तव्यम्? अतः तत्र नियमः क्रियते, किं, मध्यत्वनिमित्तम् अवधित्वं ययोः निर्णीतं भवति। अतः तत्र त्वां मां हरिः इति ययोस्तु तन्निर्णयः न तन्निर्णयः, नाम तादृशः निर्णयः नास्ति, तत्र सम्बन्धसामान्ये षष्ठी एव भवति, यथा वाक्ये द्वयोश्च अन्तरा कश्चित् इति। अत्र अवधेः निर्णयं नाम स्थानविषयः, मध्यस्थानविशेषः यः वर्तते, स्थलविशेषः यः वर्तते, तादृशस्थलविशेषस्य अवधिभूतस्य तत्र विवक्षिते सति तु तादृश अवधिभूते विवक्षिते सति तु यस्य निश्चयः नास्ति, तत्र तु षष्ठी एव भवति इति। तत्र कथं निश्चयः न जातः वर्तते इत्यदर्थं तु भाष्यस्य प्रयोगः अपि तत्र गत्वा सकृत् अस्माभिः द्रष्टव्यः। समीचीनम् इति कैयटाचार्यः कथयति। अग्रे उच्यते, तर्हि अन्तरान्तरेण युक्ते इत्यपि कश्चन प्रकारः उपपदविभक्तेः पठितः। अधुना कर्मप्रवचनीयसंज्ञकाः केचन शब्दाः भवन्ति, कर्मप्रवचनीयसंज्ञा एव तेषां कृता भवति, एवं खलु। तेषां योगे सति अपि द्वितीया विभक्तिः भवति, अतः तां द्वितीयां विभक्तिम् अपि वयं तत्र उपपदविभक्तिकोटौ अन्तर्भावयितुं शक्नुमः, एवं खलु। नाम कारकविभक्तिः एषा न भवति, या इतः अग्रे अपि अस्माभिः
पठिष्यते अधुना। समीचीनं। तत्र कथयति सूत्रं वर्तते, नाम अधिकारसूत्रं वर्तते। कर्मप्रवचनीयाः इति अधिकृत्य इति। एवं खलु तत्र कर्मप्रवचनीयाः इति प्रथमाविभक्तेः बहुवचनान्तम् एकमेव पदं भवति। पारिभाषिकः अयं शब्दः भवति। कर्मप्रवचनीयसंज्ञामपि कथयति। नाम इतः अग्रे ये वक्ष्यन्ते तेषां कर्मप्रवचनीयसंज्ञा भवति। किञ्च अधिकारसूत्रमपि इदं भवति। विभाषा कृञि इति एकं सूत्रं किल, प्रथमाध्यायस्य चतुर्थपादस्य 97तमं सूत्रं भवति। इदं तु 83तमं सूत्रं वर्तते इत्यपि स्मर्तव्यम्। अतः 97तमात् सूत्रात् पूर्वं कर्मप्रवचनीयाः इत्यतः च आरभ्य तत्र अयम् अधिकारः भवति। एवं खलु, नाम अधिकारसूत्रम् इदं भवति इति भावः। एवं खलु। व्याख्याता तु कथयति प्राग्रीश्वरान् निपाताः इति पर्यन्तम् इति बोध्यम्। तथा तु वक्तुं न शक्यते। कुतः? यतोहि भवन्तः प्राग्रीश्वरान् निपाताः इति सूत्रस्य स्थितिं पश्यन्ति अष्टाध्याय्यां, तर्हि षट्पञ्चाशं सूत्रं तद्भवति। एवं खलु। इदं कथितं सूत्रम् इति चेत् 83तमं सूत्रं भवति वा न वा? अतः 83तमम् इदं यत् सूत्रं वर्तते तस्य तु अधिकारः अग्रे खलु भवेत्, पृष्ठे न खलु भवति। अतः प्रमादवशात् व्याख्यात्रा प्राग्रीश्वरान् निपातः इति पर्यन्तमित्युक्तम्। अपि च सम्पादकः अपि तत्र पादटिप्पणीं ददाति, नाम इदं न युज्यते अथवा इदं बालमनोरमाकारमतम् अथवा किमपि तत्र परिष्काराय तत्र प्रयतते कः, सम्पादकः। परन्तु सः अपि पादटिप्पणीरूपेण अत्र अवधानं न कृतवान्। अतः इदं प्रमादवशात् जातं वर्तते इति अहं चिन्तयामि। मम चिन्तने प्रमादः यदि स्यात् तर्हि भवद्भिः परिष्करणीयं, तावदेव। अहं तु तदेव पश्यन्नस्मि। तत्र प्राग्रीश्वरान् निपाताः इति 56 सूत्रं वर्तते, इदं तु 83तमं सूत्रं वर्तते। अतः सुतरां तथा न भवति। परन्तु अन्यान् तत्र व्याख्याग्रन्थान् काशिकादीन् वा पश्यामः तर्हि, अथवा अन्याः व्याख्याः यदि वा पश्यामः, अथवा तत्र प्रयोगानुसारं यदि निर्णयं कुर्मः तर्हि विभाषा कृञि इत्यतः पूर्वमेव अयम् अधिकारः अन्तर्भवति इति। समीचीनम्। अतः अत्र किञ्चित् परिष्करणीयं भवतु। अस्तु, तर्हि अग्रे अत्र सूत्रम् उच्यते। सूत्रं भवति एवं, साक्षात् अग्रिममेव सूत्रं वर्तते, 84तमं सूत्रम्। अनुर्लक्षणे इति। एवं खलु। तत्र अनुः इति प्रथमं पदं प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। लक्षणे इति सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। कर्मप्रवचनीयाः इति अधिकारसूत्रं तु अत्र लभ्यते एव। संज्ञासूत्रमपि तद् वर्तते, नाम संज्ञामपि ज्ञापयति तत् सूत्रं, संज्ञामपि विधत्ते तत्सूत्रम् अथवा विदधाति। एवं तत्र किमत्र व्याख्यात्र उच्यमानं वर्तते तद् द्रष्टव्यं। लक्षणे द्योत्ये, मूले सूत्रार्थः द्रष्टव्यः। लक्षणे द्योत्ये अनुरुक्तसंज्ञः स्यात्। लक्षणः यदा द्योत्यमानः अथवा द्योत्यते
अथवा ज्योत्यः भवति लक्षणः, तदा अनु इति यः शब्दः वर्तते तस्य अनु इत्येतस्य कर्मप्रवचनीयसंज्ञा भवति। उक्तसंज्ञा स्यात्। नाम का संज्ञा उक्ता वर्तते इति चेत् कर्मप्रवचनीयसंज्ञकः भवति। कर्मप्रवचनीयाः इति उक्तं खलु। नाम कस्यचित् एकस्य कर्मप्रवचनीयत्वं न भवति इति कृत्वा बहुवचनं तत्र प्रयुक्तं। कर्मप्रवचनीयाः इति एवं खलु। कथयति लक्षणे द्योत्ये इति। अग्रे कथयति लक्ष्यलक्षणभावसम्बन्धे द्योत्ये इत्यर्थः। एवं खलु। उक्तसंज्ञा तदुक्तं कर्मप्रवचनीयसंज्ञा इत्यर्थः। अस्तु अग्रे इदानीं लक्षणं नाम किं? लक्षणे द्योत्ये इति उक्तं खलु। परन्तु लक्षणं नाम किं तत् खलु ज्ञेयम्। अतः किं नाम लक्षणम् इत्येतस्मिन् विषये अग्रे कथयन् अस्ति व्याख्याता। कथयति लक्ष्यते ज्ञायते अनेन इति लक्षणम्। एवं खलु। येन लक्ष्यते अथवा ज्ञायते, सरलीकृत्य कथयति लक्ष्यते अर्थात् ज्ञायते। ज्ञा अवबोधने अर्थे प्रयुज्यते धातुः। लक्ष्यते अर्थात् ज्ञायते अनेन इति लक्षणं भवति। सम्यक् कथयति तच्च हेतुभूतं विवक्षितं। तल्लक्षणं हेतुभूतम् अत्र विवक्षितं वर्तते इति भावः। एवं खलु। न तु वृक्षं प्रति विद्योतते विद्युत् इतिवत् चिह्नमात्रम्। एवं खलु। नाम कारणभूतमेव अत्र लक्षणं विवक्षितं वर्तते, हेतुभूतं विवक्षितं वर्तते। न तु वृक्षं प्रति विद्योतते विद्युत् इतिवत् चिह्नमात्रं। चिह्नमात्रं तु अत्र न विवक्षितं वर्तते इति भावः। तदा अनुपदमेव अग्रे स्फुटीभविष्यति यदा वृक्षं प्रति विद्योतते विद्युत् इति यदा वयम् अग्रे पठिष्यामः तदा। सम्यक्। तर्हि सामान्यतया लक्षणं नाम किम् अत्र श्रोतव्यं, ततः परम् उदाहरणेषु अत्र स्फुटीभविष्यति। कथयति तथा सति लक्षणेऽर्थम् इत्येव सिद्धेः इति वक्ष्यते। नाम यदि तु अत्र लक्षणं चिह्नमात्रं विवक्ष्यते तर्हि तु लक्षणेऽर्थं भूत आख्यानभागवीप्सासु प्रतिपर्यनवः इत्यनेन कर्मप्रवचनीयत्वं सिद्ध्यति इति तत्र वृक्षं प्रति विद्योतते विद्युत् इत्याद्युदाहरणसाधनवेलायां विषयः स्फुटतां यास्यति, स्फुटो भविष्यति। सम्यक्। एवं खलु। तर्हि अनुर्लक्षणे इत्यत्र उक्तः लक्षणशब्दः भिन्नार्थम् आवहति। लक्षणेऽर्थम्भूताख्यानभागप्रतिपर्य कथं लक्षणेऽर्थम्भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रे लक्षण इति शब्दः यः उक्तः तस्मिंश्च लक्षणशब्दे कश्चन सूक्ष्मः भेदः, अर्थगतः भेदः वर्तते इति भावः। एवं खलु। अग्रे उच्यते अनेन क्रियायोगे एव कर्मप्रवचनीयसंज्ञा इति सूचितम्। नैव ततः पूर्वं किमपि कथयन् अस्ति। गत्युपसर्गसंज्ञापवाद इति मूले उक्तं खलु। गत्युपसर्गसंज्ञापवादः नाम कर्मप्रवचनीयसंज्ञा या वर्तते सा संज्ञा गतिसंज्ञायाः उपसर्गसंज्ञायाः च अपवादसंज्ञा भवति। तस्याः अपवादत्वेन गतिसंज्ञायाः उपसर्गसंज्ञायाः बाधे प्रयोजनं किं तदपि अनुपदमेव अत्र ज्ञातुं भविष्यति, वक्ष्यते। तद्विषये अपि वक्ष्यते। कथयति अनेन क्रियायोगे एव कर्मप्रवचनीयसंज्ञेति सूचितं वा न वा? नाम इति उक्त्वा क्रियायोगे एव कर्मप्रवचनीयसंज्ञा भवति। कस्यचित् अन्यस्य शब्दस्य योगे यदि एषः अनुपठितः वर्तते तदा अस्य कर्मप्रवचनीयसंज्ञा न भवति
इति अत्र सूचितम् इति भावः। एवं खलु। अग्रे कथयति कर्मप्रवचनीयाः इति महासंज्ञाकरणसामर्थ्यात् अन्वर्थत्वम्। एवं खलु। न महासंज्ञा कृता वर्तते खलु, अतः अन्वर्थसंज्ञा एषा वर्तते। कथयति कर्मेति क्रिया उच्यते, नाम कर्म नाम अत्र क्रिया। तां प्रोक्तवन्तः इति कर्मप्रवचनीयाः। अत्र यत् कर्म अस्माभिः पठितम् अधुनैव नाम अस्मिन् प्रकरणे एव तत्कर्म अत्र कर्मशब्देन न बोध्यं, परन्तु कर्म इत्यनेन काचित् क्रिया विवक्षिता वर्तते। तां प्रोक्तवन्तः नाम तां क्रियाम् अथवा तत्कर्म प्रोक्तवन्तः ये ते कर्मप्रवचनीयाः। कथयति भूते कर्तरि बाहुलकात् अनीयर् प्रत्ययः। यद्यपि भावकर्मणोः एव अर्थयोः अनीयर् इति प्रत्ययः भवति, यतोहि कृत्यप्रत्ययः सः वर्तते। तयोरेव कृत्यक्तखलर्थाः, तयोः नाम कयोः, भावकर्मणोः एव अर्थयोः एते प्रत्ययाः भवन्ति। कृत्यप्रत्ययोपि तत्र परिगणितः। अनीयर् प्रत्ययस्तु कृत्यप्रत्ययः वर्तते। तथापि अत्र क्रियां प्रोक्तवन्तः इति कर्मप्रवचनीयाः इति एवं रीत्या व्युत्पत्तिं पुरस्कृत्य तु इत्थं भासते यत् प्रकृते तत्र तन्नाम कर्तरिक्तप्रत्ययः, कर्तरि अनीयर् प्रत्ययः अत्र स्यात्, परन्तु तथा न। क्वचित् बाहुलकाद् कृत्यल्युटो बहुलम् इति उच्यते, अग्रे पठिष्यते अस्माभिः। बाहुलकात् क्वचित् तदेव क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः इति बहुलशब्दस्य अर्थः खलु। अतः बाहुलकात् क्वचित् अनीयर् प्रत्ययः कर्त्रर्थे अपि भवति इति भावः। कथयति ततश्च क्रियामेव न द्योतयन्ति किन्तु क्रियानिरूपितसम्बन्धविशेषं द्योतयन्ति। एवं खलु। नाम एते कर्मप्रवचनीयाः अन्वादयः ये सन्ति ते क्रियामेव न द्योतयन्ति, नाम क्रियामपि द्योतयन्ति किन्तु क्रियानिरूपितसम्बन्धविशेषं, क्रियाद्वारा निरूप्यते कश्चन सम्बन्धः यः, तं सम्बन्धविशेषं द्योतयन्ति इति भावः। एवञ्च कथयति एवञ्च अनुप्रत्यादिषु प्रत्यादयः अग्रे पठिष्यन्ते। कथयति क्रियानिरूपितसम्बन्धस्य द्योत्यत्वेन अन्वयात् तत्र गत्युपसर्गसंज्ञयोः प्राप्तिर्बोध्या। एवं क्रियायोगः जायते खलु, क्रियासम्बन्धस्य द्योत्यत्वेन अन्वयात् नाम सम्बन्धवशात्, नाम क्रियासम्बन्धः तत्र कथञ्चित् जायमानः भवति। अतः गत्युपसर्गसंज्ञयोः, गतिश्च उपसर्गाः क्रियायोगे इति आभ्यां गतिसंज्ञायाः उपसर्गसंज्ञायाः च प्राप्तिः भवति, परन्तु गतिसंज्ञाम् उपसर्गसंज्ञां च प्रबाध्य कर्मप्रवचनीयसंज्ञा प्रयुज्यते इति भावः। सम्यक्। तर्हि लक्षणे द्योत्ये अनुः कर्मप्रवचनीयसंज्ञकः भवति इति एतावता अस्माभिः ज्ञातं वर्तते। किञ्च कर्मप्रवचनीयसंज्ञा या भवति सा संज्ञा तत्र किमित्युच्यते, गतिसंज्ञायाः उपसर्गसंज्ञायाः च अपवादसंज्ञा भवति इत्यपि अस्माभिः अत्र ज्ञातं वर्तते। इदानीम् अग्रे कर्मप्रवचनीययुक्ते अथवा कर्मप्रवचनीययोगे विभक्तिः का भवति तत् अग्रिमसूत्रं कथयत् वर्तते। सूत्रमस्ति एवं, व्याख्याता इङ्गितं करोति कर्मप्रवचनीयमूले सूत्रं वर्तते कर्मप्रवचनीययुक्ते द्वितीया इति। तत्र कर्मप्रवचनीयेन युक्तः कर्मप्रवचनीययुक्तः, सम्यक्, तस्मिन् कर्मप्रवचनीययुक्ते द्वितीया कर्मप्रवचनीययुक्ते इत्यत्र सप्तमी, द्वितीया इत्यत्र च प्रथमा विभक्तिः भवति। समीचीनम्।
ततः व्याख्याता कथ्यते युक्त इति भावे क्तः, तत्र भावार्थे क्तप्रत्ययो भवति इति भावः। तदाह एतेन योग इति तत्र सूत्रार्थः द्रष्टव्यः। एतेन योगे द्वितीया स्यात्, नाम कर्मप्रवचनीयेन योगे द्वितीया विभक्तिः भवति इति भावः। सम्यक्। तर्हि अनु इति यः शब्दः तस्य लक्षणे द्योत्ये कर्मप्रवचनीयसंज्ञा अस्माभिः उक्ता पठितैव खलु, अतः तत्र उदाहरणं प्रस्तूयते अधुना। अनु इत्यस्य कर्मप्रवचनीयसंज्ञा अपि उक्ता, कर्मप्रवचनीययोगे द्वितीया विभक्तिः भवति इत्ययम् अपि विषयः तत्र अस्माभिः ज्ञातः। अतः अधुना तत्र अग्रे उदाह्रियते। किं? पर्जन्यो जपमनुप्रावर्षत् इति। पर्जन्यः जपम् अनुप्रावर्षत्, एवं खलु। अत्र इदमपि सरलतया इदमपि ज्ञातव्यं। तत्र मूले उक्तं खलु, व्याख्यात्रा उक्तं खलु, लक्ष्यते ज्ञायते अनेन इति लक्षणं। तत्प्रकारान्तरेण इत्थमपि उच्यते विद्वद्भिः, यत् अवश्यं पुनः पुनः लक्ष्यस्य ज्ञापकं भवति तद् लक्षणं भवति, एवं खलु। अस्तु, तर्हि तत्रापि उदाह्रियते। यथा तत्र अस्तु, अत्रत्यम् उदाहरणं ज्ञात्वा एव स्फुटीभविष्यति विषयः, तदेव पश्यामः। यतोहि कथञ्चित् चर्चा तु जायमाना अस्ति एव। आम्, भवतु। तर्हि तत्र पर्जन्यो जपमनु प्रावर्षत् इत्युच्यते। केनचन पृष्टं, भोः पर्जन्यवर्षणं कदा जातं, नाम वृष्टिः कदा जाता, मेघवर्षणं कदा जातम् इति। तदा उच्यते जपमनुप्रावर्षत्। नाम जपः अपि सम्पन्नः, जपानुष्ठानमपि सम्पन्नं, वृष्टिरपि अभूत्, वर्षणमपि जातम् इति। एवं खलु। कदा पर्जन्यः अवर्षत् इति प्रश्ने उत्तरमिदं, नाम अस्मिन् प्रश्ने इदम् उत्तरं तदेव कथ्यते। अत्र वृष्टिकालः उपदेश्यः, एवं खलु। उपदेश्यः वृष्टिकालः वर्तते। स च दुर्ज्ञानत्वात् शाखाग्रं प्रति द्विकलश्चन्द्रः इतिवत् प्रज्ञानं किञ्चित् अवलम्ब्यैव ज्ञाप्यः इति। वृष्टिकालः ज्ञाप्यः वर्तते, नाम वर्षणम् इति भावः, पर्जन्यवर्षणम् इति भावः। कथयति दुर्ज्ञानत्वात् शाखाग्रं प्रति द्विकलश्चन्द्रः इति कुतश्चित् कस्यचित् तत्र निदर्शनत्वम् अत्र प्रदत्तं वर्तते व्याख्यात्रा। अस्य भावः अथवा अर्थः इति तु द्रष्टव्यम्। दुर्ज्ञानत्वात् शाखाग्रं प्रति द्विकलः चन्द्रः इतिवत्। तर्हि द्विकलशब्दस्य अत्र अर्थः द्रष्टव्यः। वस्तुतः अत्र बहुव्रीहिः द्वारा निर्वाहः कर्तव्यः वा इति। द्वे कले यस्य, एवं खलु। चन्द्रमसः, सः अथवा यस्य चन्द्रस्य, सः चन्द्रः द्विकलः इतिवत्। परन्तु किं कथयति, इतिवत् प्रज्ञानं किञ्चित् अवलम्ब्यैव ज्ञाप्यः। वृष्टिकालः उपदेश्यः यः वर्तते, सः किञ्चित् प्रज्ञानम् आदाय, प्रज्ञानं नाम अत्र बोधविशेषः, एवं खलु। बुद्धिगम्यः बोधविशेषः, चिह्नम् इत्यपि अर्थः प्रज्ञानम् इत्यस्य कोशेषु प्रदत्तः वर्तते। सम्यक्। अतः किञ्चित् प्रज्ञानम् आलम्ब्य एव अत्र ज्ञाप्यः। कः ज्ञाप्यः? वृष्टिकालः ज्ञाप्यः। सम्यक्।
अर्थात् उपदेश्य अथवा उपदेश्यः वर्तते इति भावः। कथं ज्ञाप्यः इत्यत्र निदर्शनं दत्तवान् अस्ति। किं दुर्ज्ञानत्वात् नाम स च दुर्ज्ञानत्वात् नाम तस्य दुर्ज्ञानं नाम वृष्टिकालः कदा अथवा कथम् इति दुःशकं ज्ञानं यस्य तद् दुर्ज्ञानत्वं दुर्ज्ञानं दुर्ज्ञानस्य भावः दुर्ज्ञानत्वं नाम दुर्ज्ञानत्वं तत्र वर्तते। नाम सः वृष्टिकालः दुर्ज्ञानत्वात् शाखाग्रं प्रति द्विकलश्चन्द्रः इति। इदानीं शाखाग्रः यः वर्तते तं शाखाग्रं प्रति द्विकलश्चन्द्रः तं प्रति चन्द्रः द्विकलः भवति इतिवत्। नाम एतन्निदर्शनं पुरस्कृत्य नाम यथा इदं तथा अत्रापि प्रज्ञानं किञ्चित् अवलम्ब्य एव ज्ञाप्यः। नाम किञ्चित् अवलम्ब्य एव कस्यचित् अवलम्बनं स्वीकृत्य एव अत्र ज्ञाप्यः वृष्टिकालः इति भावः। इदानीम् अत्र किं विवक्षितं वर्तते अस्मिन् प्रसङ्गे इति तु द्रष्टव्यं। नाम शाखाग्रं प्रति द्विकलः चन्द्रः इति क्वचित् काव्ये प्रयोगः वा अन्यत्र प्रयोगः वा इति अस्मिन् विषये तु किञ्चित् अत्र विचारणीयमेव। अथवा उद्ग्रन्थेषु अपि क्वचित् द्रष्टुं शक्यते। शेखरादिग्रन्थेभ्यः इदं सङ्कलय्य अत्र पठितं स्यात् इत्यपि सकृत् अनुसन्धानस्य अपेक्षा वर्तते। सम्यक्। अतः प्रकृते सद्यः वयम् अग्रे गच्छन्तः स्मः। जपोत्र प्रज्ञानम् एवं खलु नाम जपः अत्र प्रज्ञानं वर्तते। प्रज्ञानं नाम लक्षणम् इत्यस्य कृते एव खलु कथयन्नस्ति एषः मानवः। तत्र लक्ष्यते ज्ञायते अनेन इति लक्षणं कथयति। तत्र जपकाले पर्जन्यः प्रावर्षति इति सम्भवति। हेतुभूतजपः अत्र हि लक्षणं हि अत्र लक्षणं तदेव जपः प्रज्ञानं नाम लक्षणम् इत्येव। जपः अत्र लक्षणं वर्तते हेतुभूतजपः कथयति। हेतुत्वं च पूर्वकालवृत्तित्वघटितं नाम जपः पूर्वं जातः वर्षणं पश्चात् जातं कथयति। एवञ्च वर्षहेतुभूतवरुणजपोत्तरकाले वर्षणं भवतु इत्येतदर्थं वरुणजपविशेषः कृतः। तस्मिन् काले पर्जन्यः प्रावर्षत् इति उत्तरं पर्यवस्यति इति उत्तरं तत्र सम्भवति इति भवति इति भावः। तत्र लक्षणत्वं हेतुत्वं च इति द्वयं द्वितीयार्थः नाम या द्वितीया तत्र विहिता भवति। जपम् इति द्वितीया अस्ति खलु। लक्षणत्वं हेतुत्वं च नाम लक्षणत्वमपि तत्र वर्तते हेतुत्वम् अपि तत्र वर्तते इति भावः। तदुभयम् अनुना द्योत्यते। अनु इत्यनेन शब्देन द्योत्यते स्फोर्यते इति भावः। समीचीनं कथयति। लक्षणत्वं च ज्ञानजनकज्ञानविषयत्वं नाम ज्ञानस्य जनकं यज्ञानं वर्तते तादृशज्ञानविषयत्वं तादृशः ज्ञानं यस्य विषयः अथवा ज्ञानरूपी यद्विषयं वर्तते तद्विषयत्वं लक्षणत्वं भजते इति भावः। कथयति। जपज्ञानेन तदुत्तरकालविशिष्टा वृष्टिर्ज्ञाप्यते इति भावः। नाम जपः जातः अत्र अथवा जपः कृतः इति ज्ञानं यदि जातं तर्हि तेनैव तदुत्तरकालविशिष्टा नाम तस्मात् अनन्तरं तत्र विशिष्टा वृष्टिः ज्ञाप्यते। विशिष्टा काचित् वृष्टिः तत्र ज्ञाप्यते इति भावः। कथयति। ततश्च जपात्मकहेतुज्ञानजन्यज्ञानविषयः वर्षणम् इति बोधः नाम जपमनुप्रावर्षत् इत्यनेन आहत्य कः बोधः जायते तदत्रुच्यते। जपात्मकहेतुज्ञानजन्यज्ञानविषयः वर्षणम् इति आहत्य बोधः जायते। इति सरलवचोभिः यदि कथनीयं तर्हि प्रकृते जपः सम्पन्नतां गतः ततः वृष्टिरपि जाता इति। अतः अत्र अनु इति लक्षणार्थे वर्तते नाम तेन ज्ञायते अनेन इत्युच्यते खलु। नाम जपेन अत्र ज्ञायते। आं जपः इदानीं सम्पन्नः खलु जपः जातः अतः वृष्टिः जाता खलु
अतः तादृशलक्षणे अर्थे अत्र अनु इत्येतस्य कर्मप्रवचनीयत्वं भवति। कर्मप्रवचनीययुक्ते द्वितीया इत्यनेन द्वितीया विभक्तिः भवति इति भावः। सम्यक्। तदाह हेतुभूतेति। अस्तु, हेतुभूतेति इत्यतः अग्रे समन्वयनं करिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे एषः 14 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।